स्याद्धान्यो नराचे पलाशु वशो यस्त्राम्णे अरुत्बभ्रोषु मङ्गलं बीचेनग्मं रुद्रा अवितो दक्षस्पृता सहस्रसो वैशागं हेडेमये अशोयो शर्पतिनीलग्रीवो विलोहितं तैनं गोपालशन्दः मृडयाति न नमोस्तो नीलग्रीवाय सहस्राक्षाय मीडुषे यथो यश्चत्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धनमस्तमरयोरातयोज्याम् याश्च ते हस्तैखवः पराता भगवो वपा विज्यं धनोकपर्दिनो विशल्यो बाणवावुत्तन्ने सन्नश्च वायुखयाविरस्य निसंहिता या ते हेतुमीजुष्टं हस्ते बभूवते धनोतया समानविस्तयक्षमा परिभुज परिते धन्वनो हेतिस्मान् विडक्तो विस्तृता अतो विस्तृत्वारेष्मन्निदेहितम् अवतत्तधनुष्टुकं शस्त्रासते सुते निशीर्यशल्यानां मुखास्यो निषुम्नाभौ नमस्तयायुधाय नातृताय धिष्टवे उभाभ्यां ते नमो बाहुभ्यां तौ धन्वने मानो महान्तमुतमानो अर्भकं मानवुच्यन्तमुतमानवुच्चितं मानो वदे पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिषा मानस्तोकेतनयेमान आयुकमानो गोपमानो अश्वेश्वरेरिषा मानो वीरान रुद्रवामिने वदे अश्वन्तः सदमित्वा हवामहे नमो हिरेण बाहवे सेनान्ये दिशां च पतये नमो नमः वृक्षेभ्यो हरिकेशेभ्ये पशूनां पतये नमो नमः शखपिञ्जराय तुषेमते पतेनां पतये नमो नमः हरिकेशायोपवीतने पुष्टानां पतये नमो नमः बबलुषाय व्याधिने अन्नानां पतये नमो नमः भवस्वेत्वे जगतां पतये नमो नमः रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमः रोहिताय स्तपते वृक्षाणां पतये नमो नमः भुवन्ते वारिवस्थिताय औषधीनां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय।